दैत्यगृहतां दीक्षता त्वयि धृता स वा स्वां विचिन्वते शरदुदाशये साधुजातसर सरसिजोदरा श्रीमुषादृशां सुरतनादते शुल्कदासिका वरद विघ कि विषजलाप्यल राक्ष वर्षमाता वैद्युतानला वृषभया विश्व भया वृषभती वयम रक्षिता मुहूर् न खलु गोपिका नन्दनो भवान् अखिलदेहिनाम् अन्तरात्मदृग् विश विकलसाधितो विश्वगुप्तये सक उदेवान् कुले विरचिताभयं विष्णुदुर्यते शरणमीयुषां संस्कृते भयात् करसरो कान्तकामदम् शिरसि देहिना श्रीकरग्रहम् व्रजनार्तिहन् वीरयोषितां निजजन स्मया वंसनस्मिता भजस के भवात् किङ्करीस्मनो जलरुहाननं चारुधर्षया प्रणददेहिनां पापकर्षणं तृणचरानुगं श्रीनिकेतनं फणि फनार्पितं ते पदाम्बुजं कृणुकृशेषुना ृन्तिहृच्चयम् मधुरया गिरा वल्लुवाक्यया बुधमनोज्ञया पुष्करेक्षणा विधिकरीरिमा वीरमोह्यते अदरसीतुना प्याययस्वना तव कदामृतम् विरीडितम् कल्मशापहं श्रवणमङ्गलम् श्रीमदातम् भुवि गृणन्ति ते भूरिदाजिना प्रहसितम् प्रिया प्रेमभीषणम् विरहनञ्च ते ध्यानमङ्गलम् रहसि संविदो यावृदिदृशा कुह कनो मना क्षोभयन्ति चलसि यद्वजाचारयन् पशून् नलिनसुन्दरम् नादथे पदम् श्रीलतृणाम् कुरै सीलतीदिना गच्छति दिनपरीक्षये नीलकुन्तले वनरुहाननम् बिव्रदावृतम् गणरजस्फलम् निदर्शयन् मुहो मनसि न स्मरम् वीरयच्छसि प्रणतकामिदम् पद्मचार्चितम् रणिमण्डलम् द्येयमापदे चरणपङ्कजम् शन्तमञ्जते रमणनास्तनी शर्पयादिहन् सुरतवर्तनम् शोकनाशनम् स्वरितवेणुना चुष्टिस्तु चुम्बितम् इतरराघवे स्मारणं नृणा वितरवीरना स्थेदरामृतम् अटति यद्भवान् वह्निर्कानम् त्रुटिगृदयति त्वामपश्यताम् कुटिलकुन्तलम् श्रीमुकते जडवुदीक्षताम् भक्षकृदृशाम् पतिसुतान् मया भातृ भ्रातृबान्धवान् अतिविलङ्घ्यते अत्युतागता गतिविवस्तवोद्गीतमोहिता किवयोषिता कश्चिन्निशी रहसि संविदं वृक्ष योधयम् ीक्षणम् प्रेमवीक्षणम् श्रियो वीक्षदा मते मुहुरति स्पृहा मुह्यते मना व्रजवनौकसां व्यक्तिरङ्गति वृचिनहन्त्यलं सारि हन्त्युलं विश्वमङ्गलम् ृहतात्मनां स्वज हृदुश्रता यन्निषूदनम् यत्ते सुजातचरणां बुरुहांस्तनेषु भीता शनैः प्रिय दधिहीकर्कशेषु ते तत् व्यदतेन किञ्च पुरपारदिर्भ्रमति वि भवदायुषां मनहा सोय प्रभुत्री मिस्टेक्स इके रुणकुना श्री सुकौवाचा इति गोप्यप्रगायस्वह प्रलप्पंचस्तिद्रदा रुरुदसु स्वरं राजन् कृष्णदर्शनलालसाः तासा माविर स्मैया मानसं मुकाम बुझुहुं पीतांबर दरस रेग्बी साक्षात्मन मतहमन मध्या हरे कृष्ण कबूतर सॉरी प्रभु त्रिमिस्टेक्स ना करूं हरे कृष्ण माता जी धन्य माता जी